ॐ आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तस्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु भमात्मनः कवचेनाव्रतो नित्यं यत्र यत्रैव यत्र गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयति कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेश्वपराजितः त्रैलोके तु पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्विताः दैवीकला भवेत्तस्य त्रैलोकेष्वपराजिताः जीवेद्वर्षशतं साग्रमपमृत्युविवर्जिताः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा खेचराश्चैवो जलजाश्चोपदेशिकाः सहजा कुलजामाला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवैतालाः कूष्माण्डाभैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद् राज्ञस्तेजोवृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत्सप्तसतीं चण्डीं कृत्वा तु यावद्भू यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं सिवेन सहمودति लभते परमं रूपं सिवेन सहمودति ओम इति देव्याह कवचम संपूर्णम ततस श्री जगदम्बा तो प्रिय मित्रों आपने और हमने श्री दुर्गा देवी कवच का पाठ किया और स्पष्ट रूप से अध्ययन किया जिससे कि आपको आसानी से समझ आया होगा और आप भी सहजता से पढ़ सकते हैं यह मुझे विश्वास है आगे इस प्रकार आगे अर्गला कीलक और दुर्गा सप्तशती के त्रयोदश तेरह ही अध्याय आपके समक्ष लेकर हाजिर होंगे तो आप हमारे चैनल से जुड़िए और अभी तक आपने हमारे चैनल को सब्सक्राइब नहीं किया है तो कृपया सब्सक्राइब करें बेल आइकन प्रेस करें आपके लिए और भी नई नई धार्मिक अनुष्ठान संबंधित पूजन पाठ कर्मकांड ज्योतिष संबंधित वीडियो और बेहतर आपके लिए प्रस्तुत करने का प्रयास छोटा सा प्रयास तो आप हमारे चैनल को सब्सक्राइब अवश्य करें जय माता दी जय श्री कृष्णा जय जय श्री राम कमेंट में जय माता दी अवश्य लिखिए जय माता दी